अथर्ग्वेदे द्वितीयाष्टके प्रथमोऽध्यायः। ॐ प्रवः पान्तम् रघुमन्यवोऽन्धो यज्ञम् रुद्राय मीढुषे भरध्वम् दिवो अस्तोष्यसुरस्य वीरैरिषुध्येव मरुतो रोदस्योः पत्नीव पूर्वहूतिम् वा वृषध्या उषासा पुरुधा विदाने स्तरीर्नात्कम् युतम् वसाना सूर्यस्य श्रिया सुदृशी हिरण्यैः ममत्तु नः परिज्मावसर्हा ममत्तु वातो अपाम् वृषण्वान् शिशीतमिन्द्रापर्वतायुवन्नस्तन्नो विश्वे परिवस्यन्तु देवाः उतत्या मे यशसा श्वेतनायैव्यन्तापान्तौ शिजोहुपध्यैः प्रवो न पातमपाम् कृणध्वम् प्रमातरारास्तिनस्यायोः आवोरुवण्युमौ शिजोहुपध्यै घोषे वशम् समर्जुनस्य नंशे प्रवः पूष्णे दावनाम् अच्छावोचेय वसुतादिमग्नेः श्रुतम् मे मित्रावरुणाः वेमोतः श्रुतम् सदने विश्वतस्सीम् श्रोतु न श्रोतुरादिः सुश्रोतुः सुक्षेत्रा सिन्धुरद्भिः सुषेसा वाम् वरुणमित्ररातिर्गवाम् शता वृक्षयामेषु वज्रे श्रुतरथे प्रियरथे दधानाः सद्यः पुष्टिन्निरुन्धानासो अग्मन् अस्य स्तुषे महिमघस्य राधः स चासने मनहुषः सुवीराः जनो यः वज्रेभ्यो वाजिनीवानश्वावतो रथिनो मह्यम् सूरिः जनो यो मित्रावरुणावभिधृगपो न वाम् सुनोत्यक्ष्णया धृग स्वयम् स यक्ष्मम् हृदये निधत्त आपयदीम् होत्राभिरृता वा सौराधतो नहुषोदम् सुजोतः शर्धस्तरो नराङ्गूर्तश्रवाः विसृष्टरातिर्याति बाह्लसृत्वा विश्वासु पृत्सुसतमिच्छूराः अधग्मन्ता नहुषो हवम् सूरे श्रोताः राजानो अमृतस्य मन्द्राः न भोजुभोजन्निरवस्य राधः प्रशस्तये महिना रथवते एतम् शर्धम् धामयस्य सूरेरित्यवोचम् दशतयस्य नंशे द्युम्नानि येषु वसुता तीरारन् विश्वे सन्वन्तु प्रभृतेषु वाजम् मन्दामहे दशतयस्य धासेर्द्विर्यत्पञ्च बिभ्रतो यन्त्यन्ना किमिष्टाश्व इष्टरश्मिरेतरीशारासस्तरुषरञ्जते नृन् हिरण्यकर्णम् मणिग्रीवमर्णस्तन्नो विश्वे वरिवस्यन्तु देवाः अर्योगिनः सद्य आजग्मुशीलोऽस्राश्चाकन्तुभयेष्वस्मे चत्वारो मामशर्षारस्य शिश्वस्त्रयो राज्ञ आजवसस्य जिष्णोः रथो वाम् मित्रावरुणा दीर्घाप्सास्योमगभस्तिः सूरो नाद्यौत् पृथोरथो दक्षिणाया अयोज्यैनम् देवासो अमृतासो अस्थुः कृष्णादुदस्थादर्या आविहायाश्चिकित्सन्ते मानुषाय क्षयाय पूर्वा विश्वस्माद्भुवनादबोधिजयन्ते वाजम् बृहति समुद्री उच्चाव्यख्यद्युवतिः पुनर्भूरोषा अगन्प्रथमा पूर्वहूतौ यदद्यभागम् विभजासि नृभ्य उषो देविमर्त्यत्रासु जाते देवो नो अत्र सवितादमूना अनागसो वोचति सूर्याय ग्रहम् ग्रहमहनायात्यच्छा दिवे दिवे अधिनामा दधाना सिषा सन्ति द्योतना शश्वदागारग्रमग्रविद्भजते वसूनाम् भगस्य स्वसा वरुणस्य जामिरुषः सूनृते प्रथमाजरस्व पश्चासदघ्यायो अघस्य धाता जये मतम् दक्षिणया रथेन उदीरताम् सोनृता उत्पुरन् धेरुदग्नयः शुचानासो अस्थुः
स्वाधावसो नितमसापगूढाविष्कृण्वन्त्युषसो विभातीः अपान्यदेत्यभ्या अय्यदेति विषुरूपे अहनी सञ्चरेते परीक्षितोस्तमो अन्यागुहाकरद्यौ दुषाशोषुजतारथेन सदृशीरद्य सदृशीरिदुष्वो दीर्घम् सचन्ते वरुणस्य धाम अनवद्यास्त्रिंशतं योजनान्येकैकाक्रतुम् परियन्ति सद्यः जानत्यह्नः प्रथमस्य नाम शुक्रा कृष्णादजनिष्टश्वितीची ऋतस्य योषा नमिनातिधामाहरहर्निष्कृतमाचरन्ति कन्येव तन्वा आशासदानाङ्गेषि देवि देवमियक्षमाणम् संस्मयमाना युवतिः पुरस्तादाविर्वक्षांसि कृणुषे विभाति सुसङ्काशा मातृमृष्टे वयोषा विस्तन्वम् कृणुषे दृशेकम् भद्रा त्वमुषो वितरम् यच्छन तत्ते अन्या उषसो नशन्त अश्वावतीर्गोमतीर्विश्ववा रायतमाना रश्मिभिः सूर्यस्य पराचयन्ति पुनराचयन्ति भद्रानामवहमाना उषासाः ऋतस्य रश्मिमनुयच्छमाना भद्रम् भद्रम् गतुमस्मासु धेहि उषो नो अद्य सुहवाव्युच्छास्मासु रायो मघवत्सु च स्युः उषा उच्छन्ति समिधाने अग्ना उद्यन् सूर्यपुर्विया ज्योतिरश्रेत् देवो नो अत्र सवितान्वर्थम् प्रासावेद्विपत्प्रचतुष्पदित्यै अमिनति दैव्यानि व्रतानि प्रमिनति मनुष्या युगानि ईयुषीणामुपमा शश्वतीनामायतीनाम् प्रथमोषाव्यद्यौत् एषा दिवो दुहिता प्रत्यदर्शि ज्योतिर्वसाना समना पुरस्तात् ऋतस्य मन्वेति साधु प्रजानति वनदिशो मिनाति उपो अदर्शि शुञ्झुवो न वक्षो नोधा इवाविरकृतप्रियाणि अद्मसन्नसतो बोधयन्ति शश्वत्तमागात् पुनरेयुषीणाम् पूर्वे अर्धे रजसो अप्त्यस्य गवाञ्जनित्यकृतप्रकेतुम् युप्रथते वितरम् वरीय ओभावृणन्ति पित्रोरुपस्था एवे देशा पुरुतमा दृशे कन्नाजामिन्न परिवृणक्ति जामिम् अरेपसा तन्वा आशासदानानार्भादीशते नमो विभाति अभ्रातेव पुंसदेति प्रतीचीकर्तारुगिव सनजेतनानाम् जाये वपत्यवुषती सुवासा उषाहस्रेव निरिणीते अप्साः स्वसा स्वस्रेज्यायस्यै योनिमारैकपैत्यस्याः प्रतिचक्ष्येव यच्छन्ति रश्मिभिः सूर्यस्याञ्जङ्पे समनगा इव व्राः आसाम् पूर्वासामः सुस्वसृणामपरा पूर्वामभ्येति पश्चात् ताः प्रत्नवन्नम् व्यसेर्नूनमस्मे रेवदुच्छन्तु सुदिना उषासाः प्रबोधयोषः प्रणतो मघोऽन्यबुध्यमानाः पणयः सन्तु रेवदुच्छमघवद्भ्यो मघोनिरेवत्स्तोत्रे सूनृते जारयन्ति अवेयमश्वैद्युपतिः पुरस्ताद्युङ्क्ते गवामरुणा नामनीकम् विनूनमुच्छादसति प्रकेतुर्ग्रहम् ग्रहमुपतिष्ठाते अग्निः उत्ते वयश्चिद्वसतेरपप्तन्नरश्च येऽपि तुभाजो व्युष्टौ अमासते वहसि भूरि वाममुषो देवि दाशुषे मर्त्याय अस्तोढ्भम् स्तोम्या ब्रह्मणा मे वीवृधध्वमुषतीरुषासः युष्माकम् देवीरवसासनेम सहस्रिणम् च शतिनम् च वाजम् प्रातारत्नम् प्रातरित्वा दधाति तम् चिकित्वान् प्रतिगृह्यानि धत्ते तेन प्रजाम् वर्धयमान आयूरायस्पोषेण सजते सुवीराः सुगुरसत्सु हिरण्यस्वश्वो बृहदस्मै वय इन्द्रो दधाति यस्त्वायन्तम् वसुना प्रातरित्वो मुक्षीजये वपदिमुत्सिनाति
आयमद्य सुकृतम् प्रातरिच्छन्निष्टेः पुत्रम् वसुमतारथेन अंशोः सुतम् पायजमत्सरस्य क्षयद्वीरम् वर्धय सूनृताभिः उपक्षरन्ति सिन्धवो मयो भुव ईजानम् च यक्ष्यमाणम् च धेनवाः पृणन्तम् च पपुरिम् च श्रवस्य वो घृतस्य धारा उपयन्ति विश्वताः नाकस्य पृष्ठे अधितिष्ठति श्रितो यः पृणाति सह देवेषु गच्छति तस्मा आपो घृतमर्षन्ति सिन्धवस्तस्मा इयम् दक्षिणा पिन्वते सदा दक्षिणावतामिदिमानि चित्रा दक्षिणावताम् दिवि सूर्यासः दक्षिणावन्तो अमृतम् भजन्ते दक्षिणावन्तः प्रतिरन्त आयुः मा पृणन्तो दुरितमेन आरन्माजारिषुः सूरयः सूरतासाः अन्यस्तेषाम् परिधिरस्तु कश्चिदपृणन्तमभिसंयन्तु शोकाः अमन्तान् सोमान् प्रभरे मनीषा सिन्धावधिक्षियतो भाव्यस्य यो मे सहस्रममिमीत सवानतूर्तो राजाश्रव इच्छमानः शतम् राज्ञो नाधमानस्य निष्काञ्छतमश्वान् प्रयतान् सद्य आदम् शतम् कक्षीवाङ्सुरस्य गोनान् दिविश्रवोजरमाततान उपमास्यावास्वनयेन दत्ता वधूमन्तो दशरथासो अस्थुः 60,000-सनत्कक्षीवाङ्गभिपित्रे अह्नाम् 40 दशरथस्य शोणाः सहस्रस्याग्रे श्रेणिम् नयन्ते मदच्युतः कृशनावतो अत्यान् कक्षेमन्त उदमृक्षन्त वज्राः पूर्वामनुप्रयति माददेवस्त्रीन् युक्ताम् 8 सोगाः सुबन्धवो ये विश्या इव व्रा अनस्वन्तः श्रव ईशन्त वज्राः आगधिता परिगधिता याकशीके वजङ्गहे ददातिवह्यम् यादुरीयाशूनाम् भोज्या शता उपोपमे परामृषमामे दभ्राणि मन्यथाः सर्वाहमस्मिरो नशाकन्धारीणामिवाबिका अग्निम् होतारम् मन्येदास्वन्तम् वसुम् सूनुम् सहसो जातवेदसम् विप्रन्न जातवेदसम् य ऊर्ध्वया स्वध्वरो देवो देवाच्या कृपा घृतस्य बिभ्राष्टिमनुवष्टिशोचिषा जुह्वानस्य सर्पिषाः यजिष्ठन्त्वा यजमानाहुवे मज्येष्ठमङ्गिरसाम् विप्रमन्मभिर्विप्रेभिः शुक्रमन्मभिः परिज्मानमिवद्याम् होतारम् चर्षणीनाम् शोचिष्के संवृषणय्यमिमा विशः प्रावन्तु जूतये विशाः स हि पुरोचितोजसा विरुक्मदादीद्या नो भवति द्रुहन्तरः परशुर्नद्रुहन्तरः वीळुचिद्यस्य समृतौ श्रुवद्वने वयत् स्थिरम् विश्रामाणो यमतेनायते धन्वासः नायते दृढाचिदस्मानुदुर्यथाभिदेते जिष्ठाभिररटिभिर्दाष्ट्यवसेऽग्नयेदाष्ट्यवसे प्रयः पुरोणिगाहते तक्षद्वने एव शोचिषा स्थिराचिदन्नानिरिणात्योजसा निस्थिराणि चिदोजसा तमस्य वृक्षमुपरासु धीमहि नक्तय्यः सुदर्शतरो दिवातरादप्रायुषे दिवातरात् आदस्यायुर्ग्रहणवद्वेळुशर्मनसूनवे भक्तमभक्तमवोऽव्यन्तो अजरा अग्नयोऽव्यन्तो अजराः स हि शर्धो न मारुतन्तु विश्वनिरप्रस्वती शूर्वरा स्विष्टनिरार्तना स्विष्टनीः आदद्धव्यान्यादधिर्यज्ञस्य केतुरर्हणा अधस्मास्य हर्षतो हृषीवतो विश्वे जुषन्तपन्थान्नरः शुभेन बन्धाम् वितायदीङ्कीस्तासो अभिद्यवो नमस्यन्त उपवोचन्त भृगवो मथ्नन्तो दाशाभृगवः अग्निरीशे वसूनाम् शुचिर्योधर्निरेषाम् प्रियाम् अभिधीङ्गृपनिशिष्टमेधिर आवनिशिष्टमेधिरः विश्वासाम् त्वा विशाम् पतिम् हवामहे सर्वासाम् समानन्दम् पतिम् भुजे सत्यगिर्वाहसम् भुजे
अतिथिम् मानुषाणाम् पितुर्नयस्यासया अमी च विश्वे अमृता स आवयो हव्या देवेष्वावयाः त्वमग्ने सहसा सहन्तमः शुष्मिन्तमो जायसे देवतातये रयिर्न देवतातये शुष्मिन्तमो हि ते मदोद्युम्निन्तम उत क्रतुः अधस्माते परिचरन्त्यजरः सृष्टिवानो नाजर प्रवो महे सहसा सहस्वस उषर्बुधे पशुषेनाग्नये स्तोमो बभूत्वग्नये प्रतियतीम् हविष्मान् विश्वासुक्षासु जोगुवे अग्रे रेभो न जलतर्षूणाञ्जूर्निर्होतर्षूणाम् स नो नेदिष्ठन् ददृशा न आभराग्ने देवेभिः सजनाः सुचेतुना महोराजः सुचेतुना महिषविष्ठनस्कृति सञ्चक्षे भुजे अस्यै महिस्तोतृभ्यो मघवन् सुवीर्यम् मथीरुग्रो न शवसा अयञ्जायतमनुषोधरी मणिहोतायजिष्ठ उषिजामनूरतमग्निस्वमनूरतम् विश्वसृष्टिः सखीयते रयिरिव श्रवस्यते अलब्धो होता निषददिलस्पदे परिवीत इलस्पदे तञ्यज्ञसाधमपि वातयामस्य तस्य पथा नमसा हविष्मता देवताता हविष्मता स न ऊर्जामुपाभृत्यया कृपा न जूर्यति यम् मातरिष्वामनवे परावतो देवम् भाः परावताः एवेन सद्यः पर्येति पार्थिवम् मुहुर्गीरेतो वृषभः कनिक्रदद्दधद्रेतः कनिक्रदत् शतम् चक्षाणो अक्षभिर्देवो वनेषु दुर्वणीः स दोदधान उपरेषु सानुष्वग्निः परेषु सानुषु स सुक्रतुः पुरोहितोदमेदमेऽग्निर्यज्ञस्याध्वरस्य चेतति क्रत्वा यज्ञस्य चेतति कृत्वा वेधा इषूयते विश्वा जातानि पस्पशे यतो घृतश्रीरतिथिरजायतवह्निर्वेधा अजायत कृत्वा यदस्य तपिषेषु पृञ्जतेऽग्नेरवेण मरुतान्न भोज्ये शिराय न भोज्या सहिष्मादानमिन्वति वसूनाम् च मग्नना स नस्त्रासते दुरितादभिः कृतः शंसादघादभिः कृताः विश्वो विहाया अरतिर्वसुर्दधे हस्ते दक्षिणे तरनिर्नशिश्रथच्छवस्य जानशिश्रथत् विश्वस्मा इति शुध्यते देवत्राहव्यमोहिषे विश्वस्मा इत्सुकृते वारमृण्वत्यग्निर्द्वाराभ्यृण्वति समानुषे वृजने शन्तमोहितो निर्यज्ञेषु जेन्यो न विष्पतिः प्रियो यज्ञेषु विष्पतिः स हव्यामानुषाणामिडा कृतानि पत्यते स नस्त्रासते वरुणस्य धूर्तेर्महो देवस्य धूर्तेः अग्निम् होतारमीडते वसुधितिम् प्रियञ्जेतिष्ठमरतिन्येरिरे हव्यवाहन्येरिरे विश्वायुम् विश्ववेदसम्भोतारञ्यजतम् कविम् देवासो रण्डमवसे वसूयवो गीर्भिरण्डम् वसूयवाः यन्तम् रथमिन्द्रमेधसातये पाकासन्तमिषिरः प्रणयसि प्राणवद्यनयसि सद्यश्चित्तमभिष्टये करो वशश्च वादिनम् सास्माकमनवद्यतु जानवेधसामिमाम् वाचन्न वेधसाम् सश्रुति यस्मा पृतनासु कासु चिद्दक्षाय इन्द्रभरहूतये नृभिरसि प्रदूर्तये नृभिः यः शूरैः स्वा अस्सनितायो विप्रैर्वाजन्तरुता तमीशानास इरथन्तवाजिनम् वृक्षमत्यन्नवाजिनम् दस्मो हिष्मा वृषणम् पिन्वसि त्वचम् कञ्चिद्यावीररुम् शूरमर्त्यम् परिवृणक्षिमर्त्यम् इन्द्रो तदुभ्यम् तद्दिवे तद्रुद्राय स्वयशसे पित्राय वोचम् वरुणाय सप्रथः सुमृळीकाय सप्रथाः अस्माकम् इन्द्रमुष्मसीष्टये सखायम् विश्वायुम् प्रासहंयुजम् वादेषु प्रासहंयुजम् अस्माकम् ब्रह्मोदये वा पृत्सुषु कासुचित् न हि त्वा शत्रुस्तरते स्तृणोषियम् विश्वम् शत्रुम् स्तृणोषियम्
निषूनमातिमतिङ्गयस्य चित्ते जिष्ठाभिररणिभिर्नोतिभिरुग्राभिरुग्रोतिभिः नेषिणो यथा पुराणेनाशूरमन्यसे विश्वानि पूरोरपपर्षिबन्धिरासा बन्धिर्नो अच्छा प्रतद्वोचेयम् भव्यायेन्दवे हव्यो नय इषवान्मन्मरेजति रक्षोहामन्मरेजति स्वयम् सो अस्मदानिदो वधैरजेतदुर्मतिम् अवस्रवेदघशम् सोऽवतरममक्षुद्रमिव स्रवेत् वने मतद्धोऽत्र याचितन्त्याः वने मरयिम् रजिवः सुवीर्यम् रण्वम् सन्तम् सुवीर्यम् दुर्मन्मानम् सुमन्तुभिरेमिषावृचीमहि आसत्याभिरिन्द्रम् द्युम्नहूतिभिर्यजत्रम् द्युम्नहूतिभिः प्रप्रावो अस्मे स्वयशोभिरूते परिवर्ग इन्द्रो दुर्मतीनाम् दरीमम् दुर्मतीनाम् स्वयम् सारिषयध्येया न उपेशे अत्रैः हतेम सन्नवक्षति क्षिप्ता जोर्निर्न वक्षति तन्न इन्द्रराया परीणसा याहि पथाम् अनेहसा पुरो याह्यरक्षसा स च स्वनः पराक आ स च स्वास्तमीक आ पाहि नो दूरादारादभिष्टिभिः सदा बाह्यभिष्टिभिः त्वन्न इन्द्रराजातरूषसोऽग्रम् चित्वा महिमा सक्षदवसे महे मित्रम् नावसे ओजिष्ठत्रातरवितारथम् कञ्चिदमर्त्य अन्यमस्मद्रिषेः कञ्चिदद्रिवोरिरिक्षन्तम् चिदद्रिवः पाहि न इन्द्रसुष्टुतः श्रिधो वजाता सदमिद्दुर्मतीनाम् देवः सन्दुर्मतीनाम् अन्तापापस्य रक्षसस्त्राता विप्रस्य मामतः अधाहि त्वा जनिता जीजनद्वसो रक्षोहणम् त्वा जीजनद्वसो एन्द्रयाह्युपनः परावतो नायमच्छा विदथानि वसत्पतिरस्तम् राजे वसत्पतिः हवामहे त्वा वयम् प्रयस्वन्तः सुते सचा पुत्रासो न पितरम् वाजसातये मंहिष्ठम् वाजसातये पिबा सोममिन्द्रसुवानमद्रिभिः कोशेन सिक्तमवतन्नवंसकस्तादृशाणो नवंसकः मदाय हर्यतायते तु विष्टमाय धायसे आत्वा यच्छन्तु हरितो न सूर्यमहाविश्वेव सूर्यम् अविन्दद्दिवो निहितम् गुहानिधिम् वेर्नगर्भम् परिरीतमश्मन्यनन्ते अन्तरश्मनि व्रजम् वज्रीगवामि वसिषा सन्नङ्गिरस्तमः अपावृणोदिश इन्द्रः परीवृताद्वार इषः परीवृताः दादृहाणो वज्रमिन्द्रो गभस्त्योः क्षद्मेव तिग्मवसनाय संश्यत हि हत्याय संश्यत संविव्यान ओजसा शवोभिरिन्द्रमज्मना तष्टेव वृक्षम् वलिनो निवृश्चसि परश्वेव निवृश्चसि त्वम् वृथा नद्य इन्द्रसर्तवेच्छा समुद्रमसृजो रथाङ्गिव वाजयतो रथाङ्गिव इत ऊतीरयुञ्जत समानमर्थमक्षितम् धेनोरिव मनवे विश्वदोहसो जनाय विश्वदोहसः इमान् ते वाचम् वसूयन्त आयवो रथम् नधीरस्वपा अतक्षिषुः सुम्नाय त्वामतक्षिषुः शुम्भन्तो जेन्यै यथा वाजेषु विप्रवादिनम् अत्यमिव शवसे सातये धना विश्वाधनानि सातये भिनत्पुरो नवतिमिन्द्रपूरवे दिवो दासाय महिदाशुषे नृतो वज्रेण दाशुषे नृतो अतिथिग्वाय शम्बरम् गिरेरुग्रो अवाभरत् महोधनानि दयमान ओजसा विश्वाधनान्योजसा इन्द्रः समत्सु यजमानमार्यम् प्रावद्विश्वेषु शतमूतिराजिषु स्वर्मीळ्हेष्वाजिषु मनवेशासदौ रतान् त्वचम् कृष्णामरन्धयत् धक्षन्न विश्वम् दर्शाणमोषति न्यर्षसा नमोषति सूरश्चक्रम् प्रबृहज्जात ओजसा प्रपित्रे वाचमरुणो मुषायति शान आमुषायति उशनायत्परावतो जगन्नूतये कवे
सुम्नानि विश्वामनुषेवतुर्वणिनः विश्वेवतुर्वणीः स नोनं येभिर्वृषकर्मन्नुक्थैः पुरान्दर्तः पाजुभिः पाहि शग्मैः दिवो दासेभिरिन्द्रस्तवानो वा पृथीथा अहोभिरिवद्यौः इन्द्राय हिद्यौरसुरो अनम् नतेन्द्राय महे पृथिवीवरीमभिर्जुम्नसा तावरीमभिः इन्द्रम् विश्वे सजोषसो देवासो दधिरे पुरः इन्द्राय विश्वासवनानि मानुषा रातानि सन्तु मानुषा विश्वेषु हित्वा सवनेषु तुञ्जते समानमेकम् वृषमण्यवः पृथक् स्वः निश्यवः पृथक् प्रन्त्वानावन्नपर्षणिम् शोषस्य धुरिधीमहि इन्द्रन्न यज्ञैश्चितयन्त आयवस्तोमेभिरिन्द्रमाजवाः वित्वा ततस्रे मिथुना अवस्यवो व्रजस्य सातागव्यस्य निःसृजः सक्षन्त इन्द्रनिःसृजाः यद्गव्यन्ताद्वाजना स्वा अर्यन्ता समोहसि आविष्करिकृद्वृषणम् स चाभुवम् वज्रमिन्द्र स चाभुवम् विदुष्टे अस्य वीर्यस्य पूरवः पुरो यदिन्द्रशारदीरवातिरः सा सहानो अवातिरः शासस्तमिन्द्रमर्त्यमयज्जुम् शवसस्पते महीममुष्णाः पृथिवीमिमा अपो मन्दसान इमा अपः आदित्ये अस्य वीर्यस्य चर्किरन्मदे शोषन्नुषिजो यदाविथ सखीयतो यदाविथ चकर्थकारमेभ्यः पृतना सुप्रवन्तवे ते अन्यामन्यान्नद्यम् सनिष्णतः श्रवस्यन्तः सनिष्णत उतो नो अस्या वृषसो वृषेत ह्या अर्कस्य बोधि हविषो हवीमभिस्वर्षाता हवीमभिः यदिन्द्रहन्तवे मृधो वृषा वज्रिञ्चिकेतसि आमे अस्य वेधसो नवीयसो मन्मश्रुधि नवीयसः त्वन्तमिन्द्रवावृधानो अस्मयुरमित्रयन्तम् तु विजातमर्त्यम् वज्रेण शूरमर्त्यम् जहियो नो अघायति शृणुष्व सुश्रवस्तमः पृष्टन्नयामन्नपभूतु दुर्मतिर्विश्वापभूतु दुर्मतिः त्वया वयम् मघवन्पूर्व्येधन इन्द्रत्वोताः सा सह्यामपृतन्यतो वनुजामवनुष्यतः नेदिष्ठे अस्मिन्न हन्यधिवोचानुसुन्वते अस्मिन् यज्ञे विचये मा भरे कृतम् वा जयन्तो भरे कृतम् स्वर्जेशे भर आप्रस्य वक्मन्युषर्बुधः स्वस्मिन्नञ्जसि क्राणस्य स्वस्मिन्नञ्जसि अहन्निन्द्रो यथा विदेशीर्ष्णाशीर्ष्णोपवाच्याः अस्मत्राते सध्यक् सन्तु रातयो भद्रा भद्रस्य रातयाः तत्तु प्रयः प्रत्नथा तेषु शुक्मनै यस्मिन् यज्ञे वारमकृण्वदक्षयमृतस्य वारशिक्षयम् विदद्वोचेरथद्विदान्तः पश्यन्ति रश्मिभिः सखाविदे अन्निन्द्रो गवेषणो बन्धुक्षिभ्यो गवेषणः नो इत्था ते पूर्वथा च प्रवाच्ययदङ्गिरोभ्यो ऋणोरपौ रजमिन्द्रशिक्षन्नपौ रजम् ऐभ्यः समान्यादिशास्मभ्यञ्जेषि योत्सि च सुन्वद्भ्यो रन्धया कञ्चिदौरतम् हृणायन्तम् चिदौरतम् संयज्जनान् क्रतुभिः शूर ईक्षयद्धने हितेतरुषन्तः श्रवस्य वः प्रयक्षन्तः श्रवस्य वाः तस्मायुः प्रजापतिर्बाधे अर्चन्त्योजसा इन्द्र ओक्यन्दिधिशन्तधीतयो देवाङ्गच्छानधीतयाः युवन्तमिन्द्रापर्वता पुरो युधायो नः पृतन्यादपतन्तमिद्धतम् वज्रेण तन्तमिद्धतम् दूरे चत्तायच्छन् सद्गहनं यदि नक्षत् अस्माकम् शत्रून् परिशूरविश्वतो धर्मादर्शिष्टविश्वताः उभे पुनः विरोधसी ऋतेन द्रुहो दहामि सम्महीरनिन्द्राः अभिमुलग्य यत्र हता अमित्राः वैरस्थानम् परितृह्णा अशेरन् अभिमुलग्याचिदद्रिवः शीर्षायातुमतीनाम् छिन्धिवटूरिणा पदा महावटूरिणा पदा अवासाम् मघवञ्जहि शर्धो यातुमतीनाम् वैरस्थानके अर्मके महावैरस्थे अर्मके
यासान् तिस्रः 50 तत्सुते मनायति तकत्सुते मनायति पिशङ्गभृष्टिमम् हृणम् पिशाचिमिन्द्रसंवृण सर्वम् रक्षो निबर्हय अमर्मः इन्द्रदादृहिः श्रुतेनः शुशोचहि द्यौः क्षानभीषाम् अद्रिवो घृणान्नभीषाम् अद्रिवः शुष्मिन्तमो हि शुष्मिभिर्वधैरुग्रेभिरीयसे अपूरुषघ्नो अप्रतीतशूरसत्त्वभिस्त्रिसप्तैः शूरसत्त्वभिः वनोति हि सुन्वन्क्षयम् वरेण सः सुन्वानो हिष्मायजत्यवद्विषो देवानामवद्विषाः सुन्वान इत्सिषा सति सहस्रावाज्यवृतः सुन्वानायेन्द्रो ददात्याभुवम् रयिम् ददात्याभुवम् आत्वाजुवोरारहाणा अभिप्रयो वायो वहन्तिह पूर्वपीतये सोमस्य पूर्वपीतये ऊर्ध्वा ते अनुसूनृता मनस्तिष्ठतु जानति नियुत्वतारथेनायाहि धावने वायो मखस्य धावने मन्दन्तु त्वा मन्दिनो वाजविन्दवोऽस्मत्क्राणा सस्सुकृता अभिद्यवो गोभिः क्राणा अभिद्यवः यद्धक्राणा इरद्धे दक्षम् सचन्द ऊतयाः सद्ध्रीचीना नियुतो दावनेधिय उपब्रुवत ईन्धियाः वायुर्युङ्क्ते रोहिता वायुररुणा वायुरथे अजिराधुरिवोळ्हवे वहिष्ठाधुरिवोळ्हवे प्रबोधया पुरन्धिञ्जार आससतीमिव प्रचक्षय रोदसी वासयोषसश्रवसे वासयोषसाः तुभ्यमुषासः शुचयः परावति भद्रावस्त्रादन्मतेदम् सुरश्मिषु चित्राणम् येषु रश्मिषु तुभ्यम् धेनुः सपर्दुघा विश्वावसो निरोहते अजनयो मरुतो वक्षणाभ्यो दिव आवक्षणाभ्यः तुभ्यम् शुक्रासः शुचयस्तुरण्यवो मदेषोग्रा इषणन्तभुर्वण्यपामिषन्तभुर्वणि त्वान्सारीरसमानो भगमीट्टेत क्ववीये त्वम् विश्वस्माद्भुवनात्त्वासि धर्मणा सूर्यात्त्वासि धर्मणा त्वन्नो वायवेषामपूर्व्यः सोमानाम् प्रथमः पीतिमर्हसि सुतानाम् पीतिमर्हसि उतो विहुत्मतीनाम् विशाम्बपर्जुषीणाम् विश्वा इत्येधेनवो दुह्र आशिरम् घृतम् दुह्रत आशिरम् स्तीर्णम् बर्हिरुपनो याहि वीतये सहस्रेण नियुता नियुत्वते शतिनीभिर्नियुत्वते तुभ्यम् हि पूर्वपीतये देवा देवायजेभिरे प्रदे सुतासो मधुमन्तो अस्थिरन्मनायक्रत्वे अस्थिरन् तुभ्यायम् सोमः परिपूतो अद्रिभिस्पार्हावसानः परिकोशमर्षति शुक्रावसानो अर्षति तवायम् भाग आयुषु सोमो देवेषु हूयते वह वायो नियुतो याह्यस्मयुर्जुषाणो याह्यस्मयुः आनो नियुद्भिश्यतिनीभिरध्वरम् सहस्रिणीभिरुपयाहि वीतये वायो हव्यानि वीतये तवायम् भागऋत्विजः सरश्मिः सूर्ये स च अध्वर्युभिर्भरमाणा अयम् स तवायो शुक्रा अयम् सत आवाम् रथो नियुत्वान्वक्षतवसेभिः प्रयांसि सुधितानि वीतये वायो हव्यानि वीतये पिबतम् मध्वो अन्धसः पूर्वपेयम् हिवाम् हितम् वायवाचन्द्रेण राधसागतमिन्द्रश्च राधसागतम् आवान्धियो मरुत्युरध्वराङ्गुपेममिन्दुम् वर्मृजन्तवाजिनमाशुमत्यन्नवाजिनम् तेषाम् पिबतमस्मयो आनो गन्तमिहोत्या इन्द्रवायुसुतानामद्रिभिर्युवम् मदायवाजदायुवम् इमे वाम् सोमा अप्स्वासुता इहाध्वर्युभिर्भरमाणा अयम् सत वायो शुक्रा अयम् सत एते वामभ्यसृक्षत तिरः पवित्रमाशवाः
युवायवोतिरोमाण्यव्यया सोमासो अत्यव्यया अतिवायो सतोया हि शश्वतो यत्र ग्रावा वदति तत्र गच्छतम् गृहमिन्द्रश्च गच्छतम् विसूनृता ददृशेरीयते कृतमापूर्णया नियुता याथो अध्वरमिन्द्रश्च याथो अध्वरम् अत्राह तद्वहेथे मध्व आहुतीयमश्वत्थमुपतिष्ठन्त जायवोऽस्मे ते सन्तु जायवाः सा गङ्गावः सुवते पच्यते यवोनते वाय उपदस्यन्ति धेनवो नापदस्यन्ति धेनवाः इमे ये ते सुवायो बाह्वो यसोऽन्तर्नदीते पतयन्त्युक्षणो महिव्राधन्त उक्षणाः धन्वञ्चिद्ये अनाशवो जीराश्चिदगिरौकसः सूर्यस्येव रश्मयो दुर्नियन्तवो हस्तयोर्दुर्नियन्तवः प्रसुज्येष्ठन्निचिराभ्याम् बृहन्नवो हव्यम् मतिम् भरता मृळयद्भ्याम् स्वादिष्ठम् मृळयद्भ्याम् ता सम्राजा घृतासुती यज्ञे यज्ञ उपस्तुता अथैनोः क्षत्रन्न कुतश्च नाधृषे देवत्वन्नोचिदाधृषे अदर्शिगातुरुरवेवरीयसि पन्था ऋतस्य समयंस्तरश्मिभिश्चक्षुर्भगस्य रश्मिभिः युक्षम् मित्रस्य साधनमर्यम् नो वरुणस्य च अथा दधाते बृहदुक्थ्या अम्बय उपस्तुत्यम् बृहद्वयाः ज्योतिष्मतीमदितिम् धारयत्क्षितिम् स्वर्वतीमासचेते दिवे दिवे जागृहांसा दिवे दिवे ज्योतिष्मत्क्षत्रमाशाते आदित्यादानुनस्पती मित्रस्तयोर्वरुणो यातयज्जनोर्यमायातयज्जनः अयम् मित्राय वरुणाय शन्तमः सोमो भूत्वपानेष्वाभगो देवो देवेष्वाभगः तम् देवासो जुषेरत विश्वे अद्य सजोषसः तथा राजानाकरथो यदीमहर्ता बानायदीमहे यो मित्राय वरुणायाविधज्जनो नर्वाणन्तम् परिपातो अम्हसोदाश्वाम् सम्मर्तमंहसः तमर्यमाभिरक्षत्रिजूयन्तमनूव्रतम् उक्थैर्य एनोः परिभूषतिम् व्रतम् स्तोमैराभूषतिम् व्रतम् नमो दिवे बृहते रोदसीभ्याम् मित्राय वोचम् वरुणाय मीळ्हुषे स्मृळीकाय मीळ्हुषे इन्द्रमग्निमुपस्तुहिद्युक्षमर्यमणम् भगम् योग्जीवन्तः प्रजया सचेमहि सोमस्योती सचेमहि ऊती देवानाम् वयमिन्द्रवन्तो मंसीमहि स्वयशसो मरुद्भिः अग्निर्मित्रो वरुणः शर्मयम् सन्तदश्याममघवानो वयम् च इति द्वितीयाष्टके प्रथमोऽध्यायः।